ॐ श्रौद्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहरिवन्तोष्टुयमानोऽप्यगुणो विभुर्विजयते तरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तिङन्ते भावकर्मतिङ्प्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र सप्तमः पाठः गतपाठः प्रवृत्तः। अस्मिन् सप्तमे पाठे तत्र सर्वादौ वयं तत्र नोदात्तोपदेशस्य मान्तस्य नाचमेः इति सूत्रे अनाचमिकमि वमीनामिति वक्तव्यम् इति यद्वार्तिकं पठितं तत्र कमि अपि च वमि इत्यनयोः द्वयोः धात्वोः यदु नाम निषेधस्य निषेधे यद् उपसङ्ख्यानं कृतं तत्सम्बद्धानि रूपाणि वयम् उक्तवन्तः। मूले तु तावत् तत्र चिणि आयादयः इति णिङभावे अकामि इति लुङः एकमेव रूपं दत्तं। ततः णिचोः णिङिचः अपि एवमेव भवति अवामि इत्येव तत्र उक्तं। ण्यन्तादपि एवं रूपं भवति इत्युक्तं। ततः हिंसार्थकः वध इति धातुः पृथक् कश्चन धातुः वर्तते। तद् विशेषेण मूले ग्रन्थकारेण उक्तं। वधहिंसायां हलन्तः जनिवध्योश्च इति न वृद्धिः अवधि इति लुङि रूपं भवति। अन्येषु अपि लकारेषु अस्माभिः तत्र रूपाणि दृष्टानि। ततः तत्र जागृ इति धातोः गुणाभावः स्मारितः। जाग्रो विचिण्णलङित्सु इत्युक्तेः न गुणः इत्युक्तम् अजागारी इति। ततः भञ्जो आमर्दने इति धातोः कृते सूत्रम् अग्रे पठितं। भञ्जेश्च चिणि इति नलोपः विकल्पेन नलोपविधायकं सूत्रं पठितं। चिणिपरतः भञ्जधातोः नलोपः विकल्पेन भवति। अन्येषु लकारेषु अपि रूपाणि दृष्टानि। चिणि अर्थात् लुङि तत्र विशेषेण अभाजि अभञ्जि इति रूपद्वयम् अस्माभिः पठितम्। ततः अग्रे सूत्रं पठितं विभाषा चिण्णमुलोः इति। एतद् लभधातोः सन्दर्भे विशेषः पठितः। लभेर्नुमागमः वा स्यात्। चिणिपरतः णमुलिचपरतः इति अलम्भि अलाभि इत्यादीनि रूपाणि तत्र अस्माभिः दृष्टानि। अन्येषु अपि लकारेषु रूपाणि उक्तानि। ततः व्यवस्थितविकल्पत्वात् प्रादेः नित्यं नुम् इति दीक्षितमतं पुरस्कृत्य अस्माभिः प्रालम्भि इति रूपं यद्दृष्टं तत्र नित्यतया नुम् भवति इत्युक्तं। परन्तु व्याख्यायां तु अत्र खण्डनं कृतं। तदनन्तरं विशेषेण काचित् विशिष्टा व्यवस्था भाष्यादिसम्मता अस्माभिः दृष्टा। तत्र द्विकर्मकधातूनां योगे ये तावत् द्विकर्मकाः भवन्ति धातवः तत्र तेषां योगे एकं गौणकर्म भवति अपरञ्च मुख्यं कर्म भवति। तर्हि लकारविधानं तत्र गौणे कर्मणि भवेत् अथवा मुख्ये कर्मणि भवेत् इति निर्णयः कथं स्यात्। तदर्थम् अस्माभिः भाष्यसिद्धान्तं पुरस्कृत्य सङ्कलितः सार्धश्लोकः पठितः। तत्र गौणे कर्मणि दुह्यादेः प्रधाने निहृकृषवहां बुद्धिभक्षार्थयोः शब्दकर्मकाणां निजेच्छया प्रयोज्यकर्मण्यन्येषां ण्यन्तानां लादयो मताः इति वयम् एतान् श्लोकान् गते पाठे पठितवन्तः। एतेषां श्लोकानाम् अर्थः दृष्टः। एकम् उदाहरणमपि दृष्टं। तत्र गौर्दुह्यते पयः
इति उदाहरणमपि तत्र अस्माभिः दृष्टम्। अत्र गौणे कर्मणि दुह्यादेः गौणे कर्मणि लकारः भवति, लादयः भवन्ति। तत्र आदिशब्देन कृतः अपि गृह्यन्ते। तेषाम् उदाहरणमत्र दास्यते वा इति द्रष्टव्यम्, अन्यथा कृत्सु एव ज्ञास्यते। तर्हि तत्र गौः इति गौणं कर्म भवति, पयः प्रधानं कर्म भवति, अतः गौणे कर्मणि एव अत्र लकारविधानं विधीयते इति कृत्वा प्रकृते गौः इत्येतस्य अभिहितत्वात् प्रथमैव भवति। अतः तत्र पयः इति यत् मुख्यं कर्म भवति तत्र तु द्वितीया एव भवति। पयः पयसि पयांसि, पयः पयसि पयांसि, द्वितीयायामपि पयः इति समानमेव भवति इत्युक्तम्। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। प्रयोज्येति अन्येषां गत्यर्थानाम् अकर्मकाणां हृक्रो इति सूत्रोपात्तहृक्रोश्च प्रयोज्यकर्मणि लादयो मता इत्यन्वयः। अयं सार्धश्लोकः अकथितञ्च इति सूत्रस्थवार्तिकभाष्यसङ्ग्रहः इति बोध्यं। गौर्दुह्यते पय इति गोपेन इति शेषः। अत्र गोः अप्रधानकर्मत्वात् तस्मिन् कर्मणि लकारः तिङा अभिहितत्वात् गोः प्रथमा, अप्रधानकर्मत्वात् पयः इति द्वितीयान्तं तस्य तिङा अभिहितत्वात् इति द्विकर्मकं दुह् इति धातुं पुरस्कृत्य इमानि रूपाणि एतावत्पर्यन्तः व्याख्याभागः च अस्माभिः दृष्टः। तत्र यद्यपि कर्मणि लकारः दुह्यते इति अस्ति, अस्यापि अत्र अन्यानि रूपाणि अस्माभिः ज्ञातव्यानि। अत्र द्विवचनं बहुवचनं वा नूनमेव सम्भवति, यतः नायं भावविषयः, अयं तु कर्मविषयः वर्तते। अतः प्रकृते लटि अस्तु, ततः अग्रे रूपाणि वक्ष्यामः वयम्। एतावान् आहत्य विशेषः अस्माकं गते पाठे प्रवृत्तः। अयम् अस्माकं क्रमे सप्तमः पाठः भावकर्मतिङ्प्रकरणस्य प्रवृत्तः अभूत्। अधुना तावत् अस्माकं क्रमे भावकर्मतिङ्प्रकरणस्यास्य अष्टमः पाठः तत्र आरब्धो भवति। अष्टमे अस्मिन् पाठे आदौ वयं दुह्यते इत्यादीनि रूपाणि वदामः। तत्र लटि दुह्यते, दुह्येते, दुह्यन्ते, दुह्यसे, दुह्येथे, दुह्यध्वे, दुह्ये, दुह्यावहे, दुह्यामहे। लिटि दुदुहे, दुदुहाते, दुदुहिरे, दुदुहिषे, दुदुहाथे, दुदुहिध्वे, दुदुहे, दुदुहिवहे, दुदुहिमहे। लुटि दोग्धा, दोग्धारौ, दोग्धारः, दोग्धासे, दोग्धासाथे, दोग्धाध्वे, दोग्धाध्वे, एवं दोग्धाहे, दोग्धास्वहे, दोग्धास्महे। लृटि धोक्षते, धोक्षेते, धोक्षन्ते, धोक्षसे, धोक्षेथे, धोक्षध्वे, धोक्षे, धोक्ष्यावहे, धोक्ष्यामहे। लोटि दुह्यतां, दुह्येतां, दुह्यन्तां, दुह्यस्व, दुह्येथां, दुह्यध्वं, दुह्यै, दुह्यावहै, दुह्यामहै। लङि अदुह्यता, अदुह्येताम्, अदुह्यन्त, अदुह्यथाः, अदुह्येथाम्, अदुह्यध्वम्, अदुह्ये, अदुह्यावहि, अदुह्यामहि। विधिलिङि दुह्येत, दुह्येयातां, दुह्येरन्, दुह्येथाः, दुह्येयाथां, दुह्येध्वं, दुह्येय, दुह्येवहि, दुह्येमहि। आशीर्लिङि धुक्षीष्ट, धुक्षीयास्तां, धुक्षीरन्, धुक्षीष्ठाः, धुक्षीयास्थां, धुक्षीष्ठं, धुक्षीय, धुक्षीवहि, धुक्षीमहि। लुङि अदोहि, अदोहिषाताम्, अदोहिषत चिण्भावकर्मणोः इत्यादिकं स्मर्तव्यम्। अदोहिष्ठाः, अदोहिष्ठाः, अदोहिषाथाम्, अदोहिष्ठम्, अदोहिषि, अदोहिष्वहि, अदोहिष्महि। लृङि अधोक्षत, अधोक्षेताम्, अधोक्षन्त, अधोक्षथाः, अधोक्षेथाम्, अधोक्षध्वम्, अधोक्षे, अधोक्ष्यावहे, अधोक्ष्यामहे इति इमानि अत्र रूपाणि भवन्ति।
अग्रे दुह्यादिषु अग्रिमं धातुमादाय व्याख्याता व्याख्याति, मूले तु नास्ति। यथा बलिर्याच्यते वसुधाम् इति अस्ति, एवं खलु। तत्र देवदत्तादिः अथवा विष्णुः अथवा वामनः बलिः याच्यते वसुधाम्, बलिं वसुधां याचते इति अन्यथा इति आसीत् खलु, परन्तु कर्मणि लकारे बलिः याच्यते वसुधाम्। अतः प्रकृते दुह्यादेः गौणे कर्मणि दुह्यादेः, अतः बलिः अत्र गौणकर्मभूतः अकथितञ्च इति कृत्वा तस्मिन् गौणे कर्मणि लकारः, अतः बलेः उक्तत्वात् तिङा उक्तत्वात् प्रथमा भवति इति भावः। याचधातोः उदाहरणान्तरम् उपस्थापयति व्याख्याता। अविनीतं विनयं याच्यते, अत्र गौणकर्मः अविनीतः, मुख्यं कर्म विनयः, अतः गौणे कर्मणि अत्र लकारः भवति इति कृत्वा अविनीतस्य तत्र अभिहितत्वात् प्रथमा एव भवति। दुह्या च पच धातोः उदाहरणं ददाति। तण्डुलाः ओदनं पच्यन्ते, अत्र तण्डुलाः गौणकर्मभूताः, ओदनस्तु मुख्यकर्मभूतः, अतः गौणे कर्मणि एव अत्र लकारः भवति इति कृत्वा तण्डुलाः इति तत्र तस्य अभिहितत्वात् तत्र प्रथमैव भवति, एवं खलु। पचधातुः द्विकर्मकः इति कृत्वा। दुह्या च पच दण्डधातोः उदाहरणं ददाति। गर्गाः शतं दण्डिन्ते, अत्र अकथितं च इत्यनेन गर्गाणां तत्र गौणकर्मत्वं वर्तते, अतः गौणकर्मणि एव दुह्यादेः लकारः इति भाष्येष्ट्या प्रकृते गर्गाः इति अभिहितत्वात् प्रथमैव श्रूयते। शतम् इति तु मुख्यं कर्म इति कृत्वा तत्र द्वितीया एव भवति। रुधधातोः उदाहरणं प्रस्तौति व्याख्याता। व्रजो रुध्यते गाम्, तर्हि अत्रापि व्रजः इति गौणकर्म वर्तते, गौः मुख्यं कर्म वर्तते, अतः रुध्यते इति कर्मणि लकारः गौणे कर्मणि लकारो भवति इति भावः। अग्रे पृच्छधातोः उपस्थापयति उदाहरणं व्याख्याता। माणवकः पन्थानं पृच्छते, प्रकृते माणवकः गौणं कर्म, पन्थाः मुख्यं कर्म, अतः पृच्छते इति गौणे कर्मणि लकारः अत्र भवति, अतः एव माणवकस्य अभिहितत्वात् प्रथमा तत्र श्रूयते। अग्रे अवचीयते फलानि, अवसर्गपूर्वक ची धातोः योगे तत्र वृक्षः इति गौणकर्मरूपः वर्तते, फलानि इति तु मुख्यकर्मरूपाणि वर्तन्ते, अतः गौणे कर्मणि एव अत्र लकारः भवति इति कृत्वा वृक्षः इति प्रथमा श्रूयते। माणवको धर्मम् उच्यते, शिष्यते वा खलु, तत्र उच्यते शिष्यते इति कर्मणि नाम गौणे कर्मणि लकारः वर्तते इति कृत्वा माणवकः इत्येतस्य उक्तत्वात् प्रथमैव भवति, मुख्ये कर्मणि तु धर्मम् इति द्वितीयैव भवति इति भावः। शतञ्जीयते देवदत्तः इति, अत्र देवदत्तः गौणकर्मभूतः, शतं तु मुख्यं कर्म इति कृत्वा देवदत्तः इत्यत्र प्रथमा श्रूयते इति भावः। ततः अग्रे सुधां क्षीरोदधिर्मथ्यते, सुधां क्षीरोदधिः मथ्यते इति, अत्र सुधा मुख्यं कर्म, क्षीरोदधिः गौणं कर्म, अतः तत्र क्षीरोदधिः इति गौणे कर्मणि मथ्यते इति लकारः विधीयते इति कृत्वा क्षीरोदधेः
तत्र उक्तत्वात् प्रथमैव भवति। सुधाम् इति अनुक्तत्वात् मुख्यकर्मणि तु द्वितीयैव भवति इति भावः। मुषधातोः उदाहरति। देवदत्तः शतं मुष्यते। अत्र मुष्यते इति लकारः गौणे कर्मणि, गौणकर्म च अत्र देवदत्तः, अतः तस्य उक्तत्वात् प्रथमः। शतं तु मुख्यं कर्म इति कृत्वा तत्र तु द्वितीयैव भवति इति भावः। अग्रे कथयति, एषु गौणकर्मणि लकारः नाम एषु एतावता नाम गौणे कर्मणि दुह्यादेः इत्युक्तं खलु। अतः प्रकृते मुख्यकर्मणि एव लकारो भवति इति भावः। इदानीं तत्रैव कारिकायाम् उक्तं किं, प्रधाने नीहृकृशवहां, नीहृकृशवहां तु लकारः प्रधाने कर्मणि एव भवति। नाम नीहृकृशवः इत्येतेभ्यः धातुभ्यः विहितः लकारः प्रधाने कर्मणि एव भवति। विपरीतम् अस्ति, दुह्यादीनाम् अपेक्षया विपरीतम् अस्ति। कथयति, अथ प्रधाने नीहृकृशवहाम् इत्यत्र उदाहरति। अजाग्रामन्नीयते, अजाग्रामन्नीयते, ह्रियते, कृष्यते, उह्यते इति मूले पश्यन्तु अस्ति खलु। तर्हि प्रकृते मुख्यं कर्म किम् इति चेत् ग्रामः, एवं खलु। गौणकर्म किम् इति चेत् अजा, एवं खलु। तत्र कारिकायां किमुक्तं, प्रधाने नीहृकृशवः इत्यस्ति। नैव प्रधानकर्म अस्ति अत्र अजा, ग्रामः गौणकर्म, लकारः प्रधाने कर्मणि एव भवति इति कृत्वा अजा इति प्रधानकर्म, एवं खलु। तत्र प्रथमा श्रूयते अभिहितत्वात्, गौणं कर्म तु ग्रामः इति कृत्वा तत्र द्वितीया एव श्रूयते इति भावः, एवं खलु। कथयति, प्रतिक्रियम् अजा ग्रामम् इत्यन्वयेति। नाम अजाग्रामं नीयते, अजाग्रामं ह्रियते, अजाग्रामं कृष्यते, अजाग्रामम् उह्यते इत्यादीनि उदाहरणानि अत्र भवन्ति। अग्रे कथयति, उह्यते इति वहतेः यजादित्वात् सम्प्रसारणम्। अत्र अजायां प्रधानकर्मणि लकारः ग्रामस्य अनभिहितत्वात् द्वितीया इति भावः। सम्यक्। अत्र सकृत्-रूपाणि वदामः। तत्र आम्, लटि नीयते, नीयेते, नीयन्ते, नीयसे, नीयेथे, नीयध्वे, नीये, नीयावहे, नीयामहे, एवं खलु। निन्ये, निन्याते, निन्निरे, लिटि, निन्ये, निन्याते, निन्निरे, निन्निषे, निन्याथे, निन्निध्वे, निन्ये, निन्निवहे, निन्निमहे, लुटि। नेता, नेतारौ, नेतारः, नेतासे, नेतासाथे, नेताध्वे, नेताहे, नेतास्वहे, नेतास्महे। अजन्तः खलु, अतः चिणोद्भावविकल्पः आर्धधातुकेषु। अतः पक्षे चिणोद्भावपक्षे नायिता, नायितारौ, नायितारः, नायितासे, नायितासाथे, नायिताध्वे, नायिताहे, नायितास्वहे, नायितास्महे, लृटि। नायिष्यते, नायिष्येते, नायिष्यन्ते, नायिष्यसे, नायिष्येथे, नायिष्यध्वे, नायिष्ये, नायिष्यावहे, नायिष्यामहे, पक्षे नेष्यते, नेष्येते, नेष्यन्ते, नेष्यसे, नेष्येथे, नेष्यध्वे, नेष्ये, नेष्यावहे, नेष्यामहे, लोटि। नीयतां, नीयेतां, नीयन्तां, नीयस्व, नीयेथां, नीयध्वं, नीयै, नीयावहै, नीयामहै, लुङि। अनीयत, अनीयेताम्, अनीयन्त, अनीयथाः, अनीयेथाम्, अनीयध्वम्, अनीये, अनीयावहि, अनीयामहि, विधिलिङि। नीयेत, नीयेयातान्, नीयेरन्, नीयेथाः, नीयेयाथान्, नीयेध्वं, नीयेय, नीयेवहि, नीयेमहि, आशीलिङि। नायिशीष्ट, नायिषीयास्तान्, नायिषीरन्, नायिशीष्ठाः, नायिषीयास्तान्, नायिषीढ्वं, नायिषीय, नायिषीवहि, नायिषीमि,
पक्षे नेशीष्ट नेशीयास्तान् नेशीरं नेशीष्ठाः नेशीयास्थान् नेशीध्वं नेशीय नेशीवहि नेशीमहि। लुङि अनायि अनायिषाताम् अनायिषत अनायिष्ठाः अनायिषाथाम् अनायिध्वम् अनायिषि अनायिष्वहि अनायिष्महि। लृङि अनायिष्यत अनायिष्येताम् अनायिष्यन्त अनायिष्यथाः अनायिष्येथाम् अनायिष्यध्वम् अनायिष्ये अनायिष्यावहि अनायिष्यामहि। पक्षे अनेष्यत अनेष्येताम् अनेष्यन्त अनेष्यथाः अनेष्येथाम् अनेष्यध्वम् अनेष्ये अनेष्यावहि अनेष्यामहि इति इमानि रूपाणि अत्र भवन्ति। ततः ह्रियते ह्रियहरणे इति भवति, अस्यापि रूपाणि वदामः कर्मणि। लटि ह्रियते ह्रियेते ह्रियन्ते ह्रियसे ह्रियेथे ह्रियध्वे ह्रिये ह्रियावहे ह्रियामहे। लिटि जह्रे जह्राते जह्रिरे जह्रिषे जह्राथे जह्रिध्वे जह्रे जह्रिवहे जह्रिमहे। लुटि हारिता हारितारु हारितारः हारितासे हारितासाथे हारिताध्वे हारिताहे हारितास्वहे हारितास्महे। लृटि हारिष्यते हारिष्येते हारिष्यन्ते हारिष्यसे हारिष्येथे हारिष्यध्वे हारिष्ये हारिष्यावहे हारिष्यामहे। चिण्वदिडभाव पक्षे लुटि हर्ता हर्तारु हर्तारः हर्तासे हर्तासाथे हर्ताध्वे हर्ताहे हर्तास्वहे हर्तास्महे। लृटि हरिष्यते हरिष्येते हरिष्यन्ते हरिष्यसे हरिष्येथे हरिष्यध्वे हरिष्ये हरिष्यावहे हरिष्यामहे। ततः लोटि ह्रियतां ह्रियेतां ह्रियन्तां ह्रियस्व ह्रियेथां ह्रियध्वं ह्रियै ह्रियावहै ह्रियामहै। लङि अह्रियता अह्रियेताम् अह्रियन्त अह्रियथाः अह्रियेथाम् अह्रियध्वम् अह्रिये अह्रियावहि अह्रियामहि। विधिलिङि ह्रियेता ह्रियेयातां ह्रियेरन् ह्रियेथाः ह्रियेयाथां ह्रियेध्वं ह्रियेय ह्रियेवहि ह्रियेमहि। आश्लिङि हारिशीष्ठ हारिषीयास्तां हारिषीरन् हारिशीष्ठाः हारिषीयास्तां हारिषीध्वं हारिषीय हारिषीवहि हारिषीमहि। लुङि अहारि अहारिषाताम् अहारिषत अहारिष्ठाः अहारिषाथाम् अहारिध्वम् अहारिषि अहारिष्वहि अहारिष्महि। लृङि अहारिष्यत अहारिष्येताम् अहारिष्यन्त अहारिष्यथाः अहारिष्येथाम् अहारिष्यध्वम् अहारिष्ये अहारिष्यावहि अहारिष्यामहि इति इमानि रूपाणि भवन्ति। एवमेव कृशविलेखने इत्येतस्य रूपाणि वदामः। लटि कृष्यते कृष्येते कृष्यन्ते कृष्यसे कृष्येथे कृष्यध्वे कृष्ये कृष्यावहे कृष्यामहे। लिटि चकृषे चकृषाते चकृषेरे चकृषेषे चकृषाथे चकृष्ध्वे चकृषे चकृषिवहे चकृषिमहे। लुटि कृष्टा कृष्टारु कृष्टारः कृष्टासे कृष्टासाथे कृष्टाध्वे कृष्टाहे कृष्टास्वहे कृष्टास्महे। लृटि कृक्षते कृक्षेते कृक्षन्ते कृक्षसे कृक्षेथे कृक्षध्वे कृक्षे कृक्ष्यावहे कृक्ष्यामहे। लोटि कृष्यतां कृष्येतां कृष्यन्तां कृष्यस्व कृष्येथां कृष्यध्वं कृष्यै कृष्यावहै कृष्यामहै। लङि अकृष्यत अकृष्येताम् अकृष्यन्त अकृष्यथाः अकृष्येथाम् अकृष्यध्वम् अकृष्ये अकृष्यावहि अकृष्यामहि। विधिलिङि कृष्येता कृष्येयातां कृष्येरन् कृष्येथाः कृष्येयाथां कृष्येध्वं कृष्येय कृष्येवहि कृष्येमहि। ततः आशीलिङि कृक्षीष्ट कृक्षीयास्तां कृक्षीरन् कृक्षीष्ठाः कृक्षीयास्थां कृक्षीध्वं कृक्षीय कृक्षीवहि कृक्षीमहि। लुङि अकर्षि अकर्षिषाताम् अकर्षिषत अकर्षिष्ठाः अकर्षिषाथाम् अकर्षिध्वम् अकर्षिषि अकर्षिष्वहि अकर्षिष्महि। लृङि अक्रक्षत अक्रक्षेताम् अक्रक्षन्त अक्रक्षथाः अक्रक्षेथाम् अक्रक्षध्वम् अक्रक्षे अक्रक्ष्यावहि अक्रक्ष्यामहि इति इमानि अत्र रूपाणि भवन्ति। वः धातोः सम्प्रसारणचर्चा व्याख्यात्र कृता एव रूपाणि वदामः। लटि उह्यते उह्येते उह्यन्ते उह्यसे उह्येथे उह्यध्वे उह्ये उह्यावहे उह्यामहे। लिटि ऊहे ऊहाते ऊहिरे ऊहिषे ऊहाथे ऊहिध्वे ऊहे ऊहिवहे ऊहिमहे। लुटि वोढा वोढारु वोढारः वोढासे वोढासाथे वोढाध्वे वोढाहे वोढास्वहे वोढास्महे। लृटि
वक्षते वक्षेते वक्षन्ते वक्षसे वक्षेथे वक्षध्वे वक्षे वक्ष्यावहे वक्ष्यामहे लोटि उह्यताम् उह्येताम् उह्यन्ताम् उह्यस्व उह्येथाम् उह्यध्वम् उह्यै उह्यावहै उह्यामहै लङि औह्यत औह्येताम् औह्यन्त औह्यथाः औह्येथाम् औह्यध्वम् औह्ये औह्यावहि औह्यामहि विधिनि उह्येत उह्येयाताम् उह्येरन् उह्येथाः उह्येयाथाम् उह्येध्वम् उह्येय उह्येवहि उह्येमहि आशिलिङि वक्षीष्ठवक्षीयास्तां वक्षीरन् वक्षीष्ठाः वक्षीयास्तां वक्षीष्ठं वक्षीय वक्षीवहि वक्षीमहि लुङि अवाहि अवाहिषाताम् अवाहिषत अवाहिष्ठाः अवाहिषाथाम् अवाहिष्ठम् अवाहिषि अवाहिष्वहि अवाहिष्महि लुङि अवक्षत अवक्षेताम् अवक्ष्यन्त अवक्षथाः अवक्षेथाम् अवक्षध्वम् अवक्षे अवक्ष्यावहि अवक्ष्यामहि इति इमानि अत्र रूपाणि भवन्ति। अग्रे कथयति बुद्ध्यर्थस्य उदाहरति बोध्यते माणवकं धर्मः माणवको धर्ममिति वा गुरुणा इति शेषः तत्र उक्तं खलु किं बुद्धिभिक्षार्थयोः शब्दकर्मकाणां निजेच्छया गौणे कर्मणि अपि लकारः भवितुमर्हति मुख्ये कर्मणि अपि लकारः भवितुमर्हति निजेच्छया कामचारः तत्र अस्माकम् इच्छा इति भावः एवं खलु कथयति अत्र माणवके गौणकर्मणि धर्मे वा अत्र माणवके गौणकर्मणि धर्मे वा प्रधानकर्मणि ण्यन्ताल्लकारः इति भावः एवं खलु अतः बोध्यते माणवकं धर्मः माणवको धर्मम् इति वा एवं खलु तर्हि प्रकृते धर्मः मुख्यं कर्म माणवकः गौणकर्म उभयत्रापि लकारं कर्तुम् अस्माकं स्वातन्त्र्यं वर्तते इति भावः कः अत्र धातुः भवति बुध इति धातुः अवगमनार्थपरः तस्य ण्यन्तात् इदं रूपम् अस्ति इत्यपि अस्माभिः अत्र स्मर्तव्यम् सम्यक् अतः तत्र बोध्यते बोध्येते बोध्यन्ते बोध्यसे बोध्येते बोध्यत्वे बोध्ये बोध्यावहे बोध्यामहे इति इमानि रूपाणि भवन्ति। लिटि बुबुधे बुधाते बुधिरे बुधिषे बुधाते बुधिद्वे बुधे बुधिवहे बुधिमहे लुटि बोधयिता बोधयितारौ बोधयितारः बोधयितासे बोधयितासाथे बोधयिताद्वे बोधयिताहे बोधयितास्वहे बोधयितास्महे लृटि बोधिष्यते बोधिष्येते बोधिष्यन्ते बोधिष्यसे बोधिष्येथे बोधिष्यद्वे बोधिष्ये बोधिष्यावहे बोधिष्यामहे लोटि बोध्यतां बोध्येतां बोध्यतां बोध्येतां बोध्यन्तां बोध्यस्व बोध्येतां बोध्यध्वं बोध्यै बोध्यावहै बोध्यामहे लङि अबोध्यत अबोध्येताम् अबोध्यन्त अबोध्यथाः अबोध्येताम् अबोध्यध्वम् अबोध्ये अबोध्यावहि अबोध्यामहे इति बोध्येत बोध्येयातां बोध्येरन् बोध्येथाः बोध्येयातां बोध्येध्वं बोध्येय बोध्येवहि बोध्येमहि सम्यक् आशिलिङि अत्र विधिलिङि मया शब्दानि उक्तानि वा पुनः वदामि बोध्येत बोध्येयातां बोध्येरन् एवमेव सम्यक् आशिलिङि बोधयिषीष्टा बोधयिषीयास्तां बोधयिषीरन् बोधयिषीष्ठाः बोधयिषीयास्तां बोधयिषीध्वं बोधयिषीय बोधयिषीवहि बोधयिषीमहि लुङि अबोधि अबोधिषाताम् अबोधिषत अबोधिः अबोधिष्ठाः अबोधिषाताम् अबोधिष्ठम् अबोधिषि अबोधिष्वहि अबोधिष्महि लृङि अबोधिष्यत अबोधिष्येताम् अबोधिष्यन्त अबोधिष्यथाः अबोधिष्येताम् अबोधिष्यध्वम् अबोधिष्ये अबोधिष्यावहि अबोधिष्यामहि इति इमानि रूपाणि भवन्ति। किं तत्र कारिकायाम् उक्तं बुद्धिभक्षार्थयो भक्षार्थस्यापि एवं कामचारः
नाम गौणे कर्मणि वा लकारः प्रधाने कर्मणि वा लकारः भवितुम् अर्हति। तत्र कथयति व्याख्याता भक्षार्थस्य तु अश्यन्ति देवाः अमृतं हरिणा। एवं खलु अश्यते अमृतं देवान् इति वा उदाहार्यम्। एवं खलु परन्तु मूले भक्षार्थस्य उदाहरणं भोज्यते माणवकम् ओदनः। माणवकः ओदनं वा भोज्यते माणवकः ओदनः। एवं खलु माणवकः ओदनं वा इति रूपं दत्तमस्ति खलु। वस्तुतः कारिकायां भक्षार्थः नाम प्रत्यवसानार्थः एव। अतः व्याख्यात्रा मूले उक्तम् उदाहरणं दातव्यं खलु। सः तु भक्षार्थस्य तु अश्यन्ति देवामृतं हरिणा इति कथयन् अस्ति। भक्षार्थो नाम प्रत्यवसानार्थः एव खलु। तस्य तु उदाहरणं मूले प्रदत्तं दृश्यते एव। किं भोज्यते माणवकम् ओदनः। माणवकः ओदनं वा इति अस्ति। भुजधातोः इदम् उदाहरणं भवति। तत्रापि कर्मणि क्षन्तव्यं, तत्र ण्यन्तात्। एवं खलु। अतः प्रकृते माणवकः प्रधानं कर्म भवति, ओदनः तत्र अप्रधानं कर्म भवति। माणवकेन ओदनं भुज्यते। ओदनः प्रधानं कर्म भवति, माणवकः प्रधानं कर्म भवति। अतः कामचारः उभयत्रापि लकारविधाने। अतः उभयत्रापि प्रथमा भवितुमर्हति, द्वितीयापि भवितुमर्हति। एककालावच्छेदेन तु न। सम्यक्। अतः रूपाणि वदामः। भोज्यते, भोज्येते, भोज्यन्ते, भोज्यसे, भोज्येथे, भोज्यद्वे, भोज्ये, भोज्यावहे, भोज्यामहे। लिटि बुभुजे, बुभुजाते, बुभुजिरे, बुभुजिषे, बुभुजाथे, बुभुजिद्वे, बुभुजे, बुभुजिवहे, बुभुजिमहे। लुटि भोक्ता, भोक्तारौ, भोक्तारः, भोक्तासे, भोक्तासाथे, भोक्ताद्वे, भोक्ताहे, भोक्तास्वहे, भोक्तास्महे। नैव। एवमेव खलु। अथवा भोजयिता, यतः ण्यन्तः खलु। भोजयिता, भोजयितारो, भोजयितारः, भोजयितासे, भोजयितासाथे, भोजयिताद्वे, भोजयिताहे, भोजयितास्वहे, भोजयितास्महे इति स्युः। णेर्लोपः तु चिन्तनीयः। अस्तु। लृटि तत्र भोजयिष्यते, भोजयिष्येते, भोजयिष्यन्ते, भोजयिष्यसे, भोजयिष्येथे, भोजयिष्यद्वे, भोजयिष्ये, भोजयिष्यावहे, भोजयिष्यामहे। लोटि भोज्यतां, भोज्येतां, भोज्यन्तां, भोज्यस्व, भोज्येथां, भोज्यध्वं, भोज्यै, भोज्यावहै, भोज्यामहै। लङि अभोज्यता, अभोज्येताम्, अभोज्यन्ता, अभोज्यथाः, अभोज्येथाम्, अभोज्यध्वम्, अभोज्ये, अभोज्यावहि, अभोज्यामहि। विधिलिङि भोज्येता, भोज्येयातां, भोज्येरन्, भोज्येथाः, भोज्येयाथां, भोज्येध्वं, भोज्येय, भोज्येवहि, भोज्येमहि। आशीलिङि भोजयिषीष्ट, भोजयिषीयास्तां, भोजयिषीरन्, भोजयिषीष्ठाः, भोजयिषीयास्तां, भोजयिषीध्वं, भोजयिषीय, भोजयिषीवहि, भोजयिषीमहि। लुङि अभोजी, अभोजिषाताम्, अभोजिषत, अभोजिष्ठाः, अभोजिषाथाम्, अभोजिध्वम्, अभोजिषी, अभोजिष्वहि, अभोजिष्महि। लृङि अभोज्यता, अभोज्येताम्, अभोज्यन्ता। नैव। अभोजयिष्यत, अभोजयिष्येताम्, अभोजयिष्यन्त, अभोजयिष्यथाः, अभोजयिष्येथाम्, अभोजयिष्यध्वम्, अभोजयिष्ये, अभोजयिष्यावहि, अभोजयिष्यामहि इत्यादीनि रूपाणि। व्याख्याता तु तत्र भक्षार्थस्य अन्यदपि कथयति। किं भक्षार्थस्य तु अश्यन्ते देवाः अमृतं हरिणा। अश्यन्ते अमृतं देवान् इति वा उदाहर्यम्। सम्यक्। अत्र देवाः अमृतं, देवाः गौणकर्मभूताः, अमृतं मुख्यकर्मभूतं। तत्र कामचारः अस्ति। देवाः अमृतं हरिणा, अश्यन्ते देवाः अमृतं हरिणा इति देवाः इति
गौणे कर्मणि अपि लकारः भवितुम् अर्हति। अश्यन्ते अमृतं देवान् इति मुख्ये कर्मणि अमृतम् इति अस्ति, तस्मिन्नपि मुख्यं कर्म अमृतम् इति अस्ति, तस्मिन्नपि लकारः भवितुम् अर्हति इति भावः। एवं खलु। अन्यदपि उक्तं खलु तत्र कारिकायां किमुक्तं, बुद्धिभक्षार्थयोः शब्दकर्मकाणां निजेच्छया। शब्दकर्मकस्य उदाहरणं मूले न दृश्यते, अकर्मकस्य विषये तु उच्यमानं वर्तते। शब्दकर्मकाणां निजेच्छया। अस्तु पश्यामः, व्याख्याता कथयन्नस्ति। शब्दकर्मकस्य तु वेदः अध्याप्यते विधिं हरिणा, वेदम् अध्याप्यते विधिः इति वा उदाहार्यम्। सम्यक्। यदुक्तं गत्यर्थानां तत्र मकारः आगच्छेत्। गत्यर्थानाम् अकर्मकाणां हृक्क्रयोश्चेति एतेषां प्रयोज्यकर्मणि लकारः इति तत्र गत्यर्थस्य उदाहरति। एवं खलु। एवं खलु किमुक्तं? यदुक्तं गत्यर्थानाम् अकर्मकाणां, कथमयमर्थः लब्धः इति चेत् शब्दकर्मकाणां निजेच्छया इत्युक्तं खलु। प्रयोज्यकर्मणि अन्येषां, एवं खलु। नाम बुद्ध्यर्थं, भक्षार्थं, शब्दकर्मार्थं च विहाय अन्ये के अवशिष्टाः तर्हि? गत्यर्थकाः अकर्मकाश्च, तावदेव। एवं खलु। तदेव कथयति। अकर्मकाणां गत्यर्थकानां तत्र मकारं योजयन्तु। अकर्मकाणां हृक्रोश्चेत्येतेषां प्रयोज्यकर्मणि लकारः, तद् अर्धश्लोकः यः निर्मितः। प्रयोज्यकर्मण्यन्येषां ण्यन्तानां लादयो मतः। ण्यन्ताः नाम के? गत्यर्थकाः अकर्मकाः। हृक्रोश्च इत्येतेषां, एवं खलु। प्रयोज्यकर्मणि लकारः तत्र गत्यर्थस्य उदाहरति। किं? देवदत्तो ग्रामं गम्यते इति, यज्ञदत्तेन इति शेषः। इत्यस्ति विशेषः। कथयति अत्र प्रयोज्यकर्मणि देवदत्ते गमेरण्यन्ता लः, लः अर्थात् लकारः इति भावः। सम्यक्। अतः तत्र गम्यते, गम्येते, गम्यन्ते, गम्यसे, गम्येथे, गम्यध्वे, गम्ये, गम्यावहे, गम्यामहे, गमयति इत्येतस्य कर्मणि गम्यते इत्येव। सम्यक्। लिटि जग्मे, जग्माते, जग्मिरे, जग्मिषे, जग्माथे, जग्मिध्वे, जग्मे, जग्मीवहे, जग्मीमहे। लुटि गन्ता, गन्तारौ, गन्तारः, गन्तासे, गन्तासाथे, गन्ताध्वे, गन्ताहे, गन्तास्वहे, गन्तास्महे। लृटि गंस्यते, गंस्येते, गंस्यन्ते, गंस्यसे, गंस्येथे, गंस्यध्वे, गंस्ये, गंस्यावहे, गंस्यामहे। लोटि गम्यतां, गम्येतां, गम्यन्तां, गम्यस्व, गम्येथां, गम्यध्वं, गम्यै, गम्यावहै, गम्यामहै। लङि अगम्यता, अगम्येताम्, अगम्यन्ता, अगम्यथाः, अगम्येथाम्, अगम्यध्वम्, अगम्ये, अगम्यावहि, अगम्यामहि। विधिलिङि गम्येता, गम्येयातां, गम्येरन्, गम्येथाः, गम्येयाथां, गम्येध्वं, गम्येय, गम्येवहि, गम्येमहि। आशीर्लिङि गंसीष्ठ, गंसीयास्तां, गंसीरन्, गंसीष्ठाः, गंसीयास्तां, गंसीढ्वं, गंसीय, गंसीमहि, गंसीमहि। लृङि अगामि, अगंसतां, अगंसता, अगंसथाः, अगंसाथां, अगन्ध्वम्, अगंसि, अगंस्वहि, अगंस्महि। लृङि अगंस्यत, अगंस्येताम्, अगंस्यन्त, अगंस्यथाः, अगंस्येथाम्, अगंस्यध्वम्, अगंस्ये, अगंस्यावहि, अगंस्यामहि इति इमानि रूपाणि भवन्ति। एवं खलु। अकर्मकाणां विषये अग्रे कथयति। ननु अकर्मकाणां ण्यन्तानां प्रयोज्यकर्मण्येवलादयः इति व्यवस्था व्यर्था। कुतः व्यर्था? कथयति तत्र प्रयोज्यं विना अन्यस्य कर्मणः अभावात् इत्याशङ्क्य अकर्मकधातुप्रदेशः कालो भावो गन्तव्योऽध्वा च कर्मसञ्जगति वाच्यमिति वार्तिकेन अकर्मकधातूनामपि देशकालादिकर्मत्वेन ण्यन्तानां तेषां द्विकर्मकतया प्रयोज्यकर्मण्येव तत्र लादयः इति व्यवस्था प्रयोजनवती इति अभिप्रेत्य मासम् आस्यते माणवकः
एवं खलु इति ण्यन्ते प्रयोज्यकर्मणि माणवके एव लः न तु मासे कर्मणि इत्युदाहरिष्यते सम्यक् एवं तर्हि अण्यन्त्येषु अकर्मकेषु मासमास्यते देवदत्तेन इति भावे लकारो न स्यात् सकर्मकेभ्यः कर्मणि कर्तरि च लः इति नियमात् मासः आस्यते देवदत्तेन इत्येव कर्मणि मासे लकारः स्यादित्याशङ्क्य आह अकर्मकाणाम् इत्यादि मूले पश्यतु अकर्मकाणां कर्मकाणां धातूनां कालादिकर्मकाणां कर्मणि भावे च लकारः इष्यते एवं खलु इत्यपि विशिष्टा काचित् व्यवस्था अस्ति कथयति ये अकर्मकाः कर्तुरीरितं कर्म तथा युक्तं चानिसुतम् इति सूत्रसिद्धकर्मरहिताः आसु उपवेशने वृतुवर्तने इत्यादयः तेषाम् अकर्मकधातुप्रयोगे देशः कालो भावो गन्तव्यः अध्वा च कर्मसंज्ञक इति वाच्यमिति वार्तिकम् अस्माभिः पूर्वं सुष्ठु पठितं वर्तते इति वार्तिकसिद्धकर्मकाणां कर्मणि भावे च लकारः इष्यते इत्यर्थः न चेदं वार्तिकं भ्रमितव्यं भाष्ये अदर्शनात् नाम अकर्मकाणां कालादिकर्मकाणां कर्मणि भावे च लकारः इष्यते इति भाष्ये न दृश्यते कथयति किन्तु न्यायमूलकमेव कुतः न्यायमूलकं कथयति अकर्मकधातुभिर्योगे देशकालादीनां कर्मसंज्ञाविकल्पस्य भाष्याद्यभिमतत्वात् यथा चेत् तत्तथा कारकाधिकारे कर्मकधातुप्रयोगे इति वचनव्याख्यानावसरे अवोचामः नाम तत्र अस्माभिः प्रतिपादितमिति भावः तदाह मासो मासे वा आस्यते देवदत्तेन अत्र मासस्य कर्मत्वपक्षे कर्मलकारः मासस्य अभिहितत्वात् प्रथमा सम्यक् कर्मणि लकारे सति सम्यक् मासस्य कर्मत्वाभावपक्षे तु भावे लकारः मास इति सप्तमी मासमिति त्वपपाठः नाम मासमिति अत्र तथा न भवति अपपाठः सः एवं खलु इति भावः अतः मासो मासं वा आस्यते इत्येव तत्र भवति इति भावः तर्हि आस्यते इति प्रकृते भावे लकारः वर्तते मासस्य कर्मत्वाभावपक्षे तु भावे लकारः मासो मासे वा आस्यते इति तु कर्मणि एव लकारः सम्यक् अतः तत्र आस्यते आस्येते आस्यन्ते आस्यसे आस्येथे आस्यध्वे आस्य आस्यावहे आस्यामहे लिटि आमः अनुप्रयोग आम प्रत्ययः तथा कृभ्वस्तीनाम् अनुप्रयोग आसाञ्चक्रे आसाञ्चक्राते आसाञ्चक्रिरे आसाञ्चक्रिषे आसाञ्चक्राथे आसाञ्चक्रिड्वे आसाञ्चक्रे आसाञ्चक्रिवहे आसाञ्चक्रिमहे भुविलिटि आसां बभूवे आसां बभूवाते आसां बभूविरे आसां बभूविषे आसां बभूवाथे आसां बभूविड्वे आसां बभूवे आसां बभूविवहे आसां बभूविमहे क्रीन् असिरिटि आसामासे आसामासाते आसामासिरे आसामासिषे आसामासाथे आसामासिड्वे आसामासे आसामासिवहे आसामासिमहे लुटि आसिता आसितारु आसितारः आसितासे आसितासाथे आसिताध्वे आसिताहे आसितास्वहे आसितास्महे लृटि आशिष्यते आशिष्येते आशिष्यन्ते आशिष्यसे आशिष्येथे आशिष्यध्वे आशिष्ये आशिष्यावहे आशिष्यामहे लोटि आस्यताम् आस्येताम् आस्यन्ताम् आस्यस्व आस्येथाम् आस्यध्वम् आस्यै आस्यावहै आस्यामहै लङि आस्यता आस्येताम् आस्यन्ता आस्यथाः आस्येथाम् आस्यध्वम् आस्ये आस्यावहि आस्यामहि विधृङि आस्येता आस्येयाताम् आस्येरन्नास्येथाः आस्येयाथाम् आस्येध्वम् आस्येया आस्येवहि आस्येमहि आशिनि आशिषीष्टा आशिषीयास्ताम् आशिषीरन् आशिषीष्ठाः आशिषीयास्थाम् आशिषीढ्वम् आशिषीया आशिषीवहि आशिषीमहि लुङि आसि आशिषाताम् आशिषता आशिष्ठाः आशिषाथाम् आशिढ्वम् आशिषि आशिष्वहि आशिष्महि लृङि
आशिष्यता आशिष्येताम् आशिष्यन्ता आशिष्यथाः आशिष्येथाम् आशिष्यध्वम् आशिष्ये आशिष्यामहि आशिष्यामहि इति इमानि अत्र रूपाणि भवन्ति। कथयति अथ प्रकृतमनुसरति निजन्तात् तु प्रयोज्ये प्रत्ययः। तत्र उक्तं खलु प्रयोज्यकर्मणि अन्येषां ण्यन्तानां लादयो मताः। एवं खलु अकर्मकाणां विषये चर्चा जाता। इदानीं प्रयोज्यकर्मणि अन्येषां ण्यन्तानां लादयो मताः। एवं खलु ततः नाम तत्र पूर्वम् अस्याः पङ्क्तेः अस्माभिः व्याख्याता कृता खलु प्रयोज्येति नाम अन्येषां गत्यर्थानाम् अकर्मकाणां हृक्रो इति सूत्रोपात्तहृक्रयोश्च प्रयोज्यकर्मणि लादयो मताः इति खलु तत्र उक्तं व्याख्याते। अथ प्रकृतमनुसरन्ति ण्यन्तानां णिजन्तत्वादिति कथयति। णिजन्तत्वात् प्रयोज्ये प्रत्ययः कथयति आसधातोः प्रकृतिसिद्धकर्मरहितत्वेन अकर्मकातृणौ मासस्य कर्मत्वपक्षे अपि प्रयोज्यकर्मणि एव लकारः इत्यर्थः। मासम् आस्यते माणवकः इति कथयति। ण्यन्तात् प्रयोज्यकर्मणि माणवके लः नाम प्रयोज्यकर्मणि कर्मरूपः अत्र माणवकः वर्तते। प्रयोज्यकर्मरूपस्तु कश्चन देवदत्तादिः कथयति। मासस्य अनभिहितत्वात् द्वितीया अभिहितः तु माणवकः तत्र प्रथमा भवति। एवं खलु रूपाणि उक्तानि एव। हृक्रो अपि हृधातुः कृधातुः अपि अवशिष्टः खलु तत्र हृक्रोस्तु हार्यते कार्यते वा भृत्यः कटं देवदत्तेन तद्मूलेन दत्तम् इति उदाहरणं द्रष्टव्यं। हार्यते कार्यते वा भृत्यः कटं देवदत्तेन तर्हि अत्रापि प्रयोज्यकर्मणि एव लकारः। एवं खलु भृत्यः प्रयोज्यकर्ता वर्तते। प्रयोजककर्ता कः भृत्यः किमुक्तं तत्र प्रयोज्यकर्मणि अन्येषां ण्यन्तानां लादयो मतः प्रयोज्यकर्मणि एव। प्रयोज्यकर्मभूतः कः भृत्यः अतः तस्मिन् लकारः अतः तस्य उक्तत्वात् प्रथमा भवति। एवं खलु कटम् इत्यत्र तु तस्य प्रयोज्यकर्मत्वं नास्ति इति कृत्वा तत्र तु द्वितीया कर्मत्वात् द्वितीया भवत्येव इति भावः। अनुक्तत्वात् द्वितीया भवत्येव इत्यर्थः। अतः हार्यते कार्यते इत्यादीनि च रूपाणि अत्र भवन्ति इति भावः। इमानि मूलेन चर्चितानि अतः अस्माभिः अत्र रूपाणि नोच्यन्ते। हार्यते हार्यते हार्यन्ते कार्यते कार्यते कार्यन्ते इत्यादीनि अत्र रूपाणि भवन्ति इति अवगन्तव्यम्। समीचीनम्। अग्रे कथयति इति श्रीवासुदेवदीक्षितविदुषा विरचितायां सिद्धान्तकौमुदी व्याख्यायां बालमनोरमाख्यायां भावकर्मप्रक्रिया समाप्ता। मूले च कथयति इति भावकर्मतिङ् प्रकरणम्। एवञ्च विशिष्टैः प्रौढैः विचारैः प्रकरणमिदम् अत्र सम्पन्नतां गतं भवति। प्रकरणस्यास्य अन्तिमः अष्टमः च पाठः सम्पन्नः भवति। मङ्गलं कुर्मः। श्रौत्रार्हन्ति च नैर्गुण्यैर्महर्षिभिर्हरदिवन्तोष्टूयमानोऽप्यगुणो विभुर्विजयते तरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च प्रकृते अस्माकं क्रमे भावकर्मतिङ् प्रकरणस्य च अन्तिमः अयं पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः। अन्तिमः अष्टमः एषः पाठः।